सारी गरीबी दूर होकर सदा अमीरी बनी रहेगी, क्योंकि सूर्य देव को सभी ग्रहों का राजा माना जाता है और गरीबी आने का एक वजह कुंडली में उत्पन्न हुए ग्रहों का कुप्रभाव भी बताया जाता है। इसलिए कुंडली में उत्पन्न ग्रहों के कुप्रभावों को ठीक कर दिया जाए तो गरीबी के साथ साथ सभी प्रकार का बाधा अपने आप खत्म होकर जीवन भर अमीरी बनी रहेगी। भक्तों, अगर आप आर्थिक तंगी से जूझ रहे हैं और आप चाहते हैं कि आपकी जिंदगी में कभी धन की कमी न हो, तो सूर्य देव का ये 3 मंत्र आपके लिए रामबाण साबित होगा। भक्तों, शास्त्रों के बताया गया है कि जो व्यक्ति नित्य दिन सूर्य देव के इन 3 मंत्रों का जाप पाठ करते हैं या पाठ उच्चारण को श्रवण करते हैं, वह कभी दरिद्र नहीं रहते हैं। अगर आप नियमित रूप से इन मंत्रों का जाप करते हैं या मंत्र उच्चारण पाठ को श्रवण करते हैं, कुछ ही समय में आपकी गरीबी समाप्त होगी, घर में सुख समृद्धि आएगी और धन की वर्षा होगी। आप गलत काम से दूरी बनाकर सही कर्म करते रहें और कुछ देर के लिए समय निकालकर भगवान सूर्य देव का ध्यान करते हुए मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुनें और अपनी अर्जी कमेंट में लिखकर सूर्य देव के समक्ष जरूर पेश करें। सूर्य देव आपकी गरीबी खत्म करके सभी सुखों से परिपूर्ण करना प्रारंभ कर देंगे। भक्तों, सच्चे दिल से पूरा श्रवण करें, आपकी हर इच्छा पूरी होगी। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं
घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ
सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ
सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ
सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ
सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ
सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ
सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। ॐ ह्रीं घृणिः सूर्य आदित्यः श्रीं ॐ घृणिः सूर्याय नमः। ॐ सूर्याय श्रीं श्रीं महालक्ष्म्यै नमः। अगर आपको यह मंत्र उपयोगी लगी हो तो इस मंत्र को लाइक करें, दोस्त और परिवार के साथ शेयर करें और चैनल को सब्सक्राइब करते समय घंटी बजाना न भूलें। धैर्य रखें और सही कर्म करते रहें। सूर्य देव आपकी सभी मनोकामनाओं की पूर्ति शीघ्र करेंगे भक्तों।